नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायद समुद्धृतः 37तमः श्लोकः अहमत्र पठामि। यथेधांसि समिद्धोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। अतः श्लोकस्य पदच्छेदः यथा येधांसि समिद्धः अग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। अनन्तरं श्लोकस्य अन्वयः हे अर्जुन समिद्धः अग्निः येधांसि यथा भस्मसात् कुरुते तथा ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते। अन्ते श्लोकस्य सारांशश्च ज्ञानं पूर्णरूपेण अनुभूतिविषयकं भवति चेत् सकलपापानि क्षणं नश्यन्तीति अत्र भगवान् दृष्टान्तपूर्वं समर्थयति। भो अर्जुन ज्वलन् अग्निः यथा येधांसि भस्मीकरोति तथा पूर्णप्रकाशेन वर्तमाना ज्ञानाग्निः सकलपापकर्मान् भस्मीकरिष्यति इति श्लोकस्य आशयः। धन्यवादः।